यो वैतां ब्रह्मणो वेद अमृतेन अमृतां पुरीं तस्मै ब्रह्म च आयुः कीर्तिं प्रजां ददुः। भागधेयेनैवैनं प्रणयति ब्राह्मण पौरुषेय उद्धरेतु। ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति। यावतिर्वै देवतास्ता सर्वा वेदविधि ब्राह्मणे वसन्ति। तस्मात् ब्राह्मणेभ्यो वेदविद्योऽधिवेदिवि नमस्कुर्यान्नाश्लीलं कीर्तयेदेता एव देवताः प्रीणाति। ॐ शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति। शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः। श्री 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 सहस्रलिंगेश्वर स्वामी संपूर्णानुग्रह कृपाकटाक्ष फलसिद्धिरस्तु। उद्योगरंगेन व्यापाररंगेन राजकीयरंगेन दिनदिन अभिवृद्धिरस्तु। तथास्तु।